శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాం ఉపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృణ్వన్నోతిభిశ్రీదసాదనం ప్రణో దేవీ సరస్వతీ వాజేభిర్వాజినీవతి ధీనామభిత్రయవతు. గణేశాయ నమః. సరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. భద్రం కర్ణేభిః శృణుయామ దేవాః. భద్రం పశ్యేమాక్షభిర్యజత్రాః. స్థిరైరంగైః స్తుష్టువాగుంసస్తనూభిः వ్యశేమ దేవహితం యదాయుః. స్వస్తి న ఇంద్రో వృద్ధశ్రవాः. స్వస్తి నః పూషా విశ్వవేదాः. స్వస్తి నస్తార్క్ష్యో అరిష్టనేమి. స్వస్తి నో బృహస్పతిర్దధాతు. ఓం శాంతి శాంతి శాంతి. నమస్తే గణపతయే. త్వమేవ ప్రత్యక్షం తత్వమసి. త్వమేవ కేవలం కర్తాసి. త్వమేవ కేవలం ధర్తాసి. త్వమేవ కేవలం హర్తాసి. త్వమేవ సర్వం ఖల్విదం బ్రహ్మాసి. త్వం సాక్షాత్ ఆత్మాసి నిత్యం. హృతం వచ్మి సత్యం వచ్మి. అవత్వం మాం అవవక్తారం అవశ్రోతారం అవదాతారం అవధాతారం అవానోచానమవశిష్యం అవపశ్చాతాత్ అవపురస్తాత్ అవోత్తరతాత్ అవదక్షిణాతాత్ అవచోర్ధ్వతాత్ అవాధరతాత్. సర్వతో మాం పాహి పాహి సమంతాత్. త్వం వాంగ్మయస్త్వం చిన్మయః. త్వమానందమయస్త్వం బ్రహ్మమయః. త్వం సచ్చిదానందాద్వితీయోసి. త్వం ప్రత్యక్షం బ్రహ్మాసి. త్వం జ్ఞానమయో విజ్ఞానమయోసి. సర్వం జగదిదం త్వత్తో జాయతే. సర్వం జగదిదం త్వత్తస్థిష్ఠతి. సర్వం జగదిదం త్వయి లయమేష్యతి. సర్వం జగదిదం త్వయి ప్రత్యేతి. త్వం భూమిరాపో నలో నిలో నభః. త్వం చత్వారి వాక్పదాని. త్వం గుణత్రయాతీతః. త్వం అవస్థాత్రయాతీతః. త్వం దేహత్రయాతీతః. త్వం కాలత్రయాతీతః. త్వం మూలాధారస్థితోసి నిత్యం. త్వం శక్తిత్రయాత్మకః. త్వాం యోగినో ధ్యాయంతి నిత్యం. త్వం బ్రహ్మాస్త్వం విష్ణుస్త్వం రుద్రస్త్వం ఇంద్రస్త్వం అగ్నిస్త్వం వాయుస్త్వం సూర్యస్త్వం చంద్రమాస్త్వం బ్రహ్మ భూర్భువస్సు వరోం. గణాదీం పూర్వముచ్చార్య వర్ణాదీం తదనంతరం అనుస్వారః పరధరః అర్ధేందులసితం తారేణ రుద్ధం. ఏతత్తవ మనుస్వరూపం గగారః పూర్వరూపం. అకారో మధ్యమరూపం అనుస్వారశ్చ ఆంత్యరూపం. బిందురుత్తరరూపం నాథః సంధానం సగుంహితా సంధిః. సైషా గణేశ విద్యా గణకరిషిః. నిశ్రుత్ గాయత్రీ ఛందః గణపతిర్దేవతా. ఓం గం గణపతయే నమః. ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి
तन्नो नन्दी प्रचोदयात् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं सृष्ट्यादो प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदर एकदन्ताय विघ्ननाशिने शिवसुताय वरदमूर्तये नमः ॐ निधनपतये नमः निधनपदान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः स्वर्णाय नमः स्वर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत्सोमस्य सूर्यस्य सर्वलिङ्गको स्थापयति पाणिमन्त्रं पवित्रम् सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूत गमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो पुरुषस्य विद्महे महादेवस्य धीमहि तन्नो रुद्र प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुख प्रचोदयात् तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुड प्रचोदयात् वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् वज्रनखाय विद्महे तीक्ष्णदग्रेष्ठाय धीमहि तन्नो नारसिंहः प्रचोदयात् भास्कराय विद्महे महद्युतिकराय धीमहि तन्नो आदित्य प्रचोदयात् वैश्वानराय विद्महे राहीराय धीमहि तन्नो अग्नि प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्
कात्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् साईश्वराय विद्महे सत्यदेवाय धीमहि तन्नः सर्वः प्रचोदयात् साई रामाय विद्महे आत्मा रामाय धीमहि तन्नो बाबा प्रचोदयात् आञ्जनेयाय विद्महे रामदूताय धीमहि तन्नो हनुमत् प्रचोदयात् ॐ सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमान् नित्यं विश्वं नारायणगुं हरिम् विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पदिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतम् नारायणं महात्मेयं विश्वात्मानं नारायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरो ध्यानं नारायणः परः यस्य किञ्चित् जगत्सर्वं दृश्यते श्रूयते विव अन्तर्बहिस्तत्सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवम् पद्मघोषप्रदेशाशकं हृदयं चाप्यतोमुखम् अथो निश्चाप्यस्यान्तेनाभ्यामुपरितिष्ठते ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलं पत्याघोषसन्निभम् तस्यान्दसुसृगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महारग्निर्विश्वार्चिर्विश्वतो मुखः सोऽग्रभग्वदन् तिष्ठन्नाहारमजरः कविः हिर्यगोर्धमदश्यायी रश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणियोर्ध्वा व्यवस्थितः नीलतो यतमध्यस्था विद्धुल्लेखे भवाश्वरः एवार्षोकवत्तन्वे वेदाभास्वद्गणो मम तस्याशाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र श्रोक्षरः परमेश्वरः सत्यं परं ब्रह्म पुरुषं कृष्णमङ्गलम् अर्धरेदम्बरो भाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ जातवेदसे सुनवामसो मम राधीयतो निदहाधिवेदः स नः परिषदर्गानि विश्वानावे वसन्तम् दुरिताध्यग्ने तामग्निवर्णां तमसा ज्वलन्तीं वैरोचनीं कर्मफले दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरतरे नमः अग्ने त्वं पारयानभ्यो अस्मान् स्वस्तिभिर्दीर्घानि विश्वा ओश्च पृथिवी बहुलानुर्वे भवातोकायतनयाय यजयोः विश्वाणि नो दुर्गः जातवेदस्सिन्धुन्ननावादुरितादिपर्षिः अग्ने त्रिवन्मनसा गृणाणोऽस्माकं बोध्यपिता तनूनाम् हृतनाचितुं सहमानमुग्रमग्निहुं भवेम परमात्सदस्तात् स नः परिषद दुर्गानि विश्वासा मध्येवोदिदुरिताध्यग्निः रत्नोशिखमेभ्यो त्वरेषु धनात्सहोदानभ्यच्छदस्य पाञ्चाग्नेर्धनमं विप्रयस्वास्मभ्यं ततोपगमाय सस्मा ओभिर्जुष्टमहिजो निषिक्तं तवेन्द्रविष्णोर्निसञ्चरेम आगस्य पृष्ठमपि सम्पसानो वैष्णवें लोकहिमादयन्ताम् कात्यायनाय विद्महे कन्यकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् मेधा देवी दुषमाणा नहाघात् विश्वाची भद्रा सुमनस्य माना पयादिष्ठानुदमाना दुरुक्तान् बृहद्वधेम विदते सुवीराः पयाजुष्टऋषर्भवति देभित्वया ब्रह्मा गतश्रेरुदत्वया पयाजुष्टश्चित्रं विन्दते वशुसानोजुषत्पत्रविणो न मेदे मेधां महेन्द्रो ददातु मेधां देवे सरस्वते मेधां मे अश्विना उमावा दत्तां पुष्करस्य
सहस्रजा अप्सरासु जया मेधा गन्धर्वेषु जयन्मनः दैवी मेधा सरस्वती सामां मेधासुरभिर्युता स्वाहा आवां मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगते जगम्याम् ऊर्जस्वते वयसा विन्वमाना सामां मेधासु प्रतीकादुषन्ताम् मयि मेधां मयि प्रजा मयि अग्निस्तेजो ददातु मयि मेधां मयि प्रजा मयीन्द्र इन्द्रियं ददातु मयि मेधां मयि प्रजा मयि सूर्यो भ्राजो ददातु हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात् कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानसो हरेण रागं निहितं गुहायां विभ्राजते यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोगाध्यतयः शुद्धसत्त्वा हे ब्रह्मलोके दुवरान्तकाले परामृता परिमुच्यन्ति सर्वे नखरं विभावं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यसगस्तम् तत्रापि दग्रं गगनं विशोखस्तस्मिन् यदन्तः तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वर ॐ नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवहुतो दैशभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदधे नमः या दैषु शिवतमा शिवं बभूवधे तनुः शिवा शरव्या या तवदया नो रुद्रमृणय या ते रुद्र शिवा तनूरघोरा पापकाशिनी तयानस्तनुभाषन्तमया गिरिशन्धाभिचाकशी यामिषुं गिरिशन्तहस्ते विभर्चस्तवे शिवाङ्गिरध्रतां कुरु माहि गुंसे पुरुषं जगत् शिवेण वचसाद्भागिरिशाच्छावदामसि यथा नः सर्वमिज्जगत् यक्ष्मगुं सुमना असत् अद्य बोधदति भक्ता प्रथमो देव्योऽभिषक् अयीगुच्च सर्वान् जम्पयन् सर्वाच्चयातु धान्यः असौ व्यस्ताम्रो अरुणोद बभ्रस्तु मङ्गलः ये क्षेमागुं रुद्राभितो दीक्षश्रुता सहस्रसो वैशाखुं हेडहीमहे असौ व्योमसर्पधि नीलग्रीवो विलोहितः उदैनं गोपादृशन्नदृशन्नदहार्यः उदैनं विश्वाभूतानि दृष्टो मृणयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अहो ये अस्य सुत्वानोऽहं देभ्यो करन् नमः प्रमुञ्चदन्वनस्तमुपयोराग्नियोर्जाम् याश्च देहस्तैषवः पराता भगवो मम अवदत्यधनुस्त्वगुं सहस्राक्षशते शते निशीलशल्यानां मुखा शिवो नः सुमना भव यज्जिन्दनर्कवर्धिनो विशल्यो बाणभागुं मुत अनेशन्नस्ते शवापुरुष्य निशङ्कतिः याते हे धर्मे दष्टमहस्ते बभूव धेनुः तयास्मान् विश्वधस्वमयक्ष्मया वरिभुजा नमस्ते अस्त्वायुधायान तथाय धृष्णवे भवाभ्यामुदते नमो बाहुभ्यां तव तन्वने हरिते तन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यजुस्तभारे अस्मन्निदेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः हर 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 नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः कीर्त्याय च कूल्याय च नमः भार्याय च भार्याय च नमः प्रदरणाय चोत्तरणाय च नमः आधार्याय च लाभ्याय च नमः शिवाय च भेन्याय च नमः सिगत्याय च प्रभाख्याय च ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्
उर्वारुकमवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवन्दनान् मृत्योर्मुक्षीयमामृतात् संच मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भद्रञ्च मे त्रयश्च मे वस्यश्च मे यशश्च मे मखश्च मे द्रविणञ्च मे यन्ता च मे धत्ता च मे श्रेमश्च मे धृतिश्च मे पुष्पञ्च मे महश्च मे संयश्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे श्रीरञ्च मे रयश्च मरुदञ्च मे मृदञ्च मे यक्ष्मञ्च मे रामयश्च मे जीवादुश्च मे दीर्घायुध्वञ्च मे रमित्रञ्च मे भयञ्च मे युगञ्च मे श्रेणञ्च मे घोषाच मे सुधृञ्च मे ॐ शान्ति शान्ति शान्तिः मां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रभावा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति अनिर्वा अपामायतनम् आयतनवान् भवति योऽग्नेरायतनं वेद आयतनवान् भवति आपो वा अग्नेरायतनम् आयतनवान् भवति एवं वेद योऽपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति असौ वै तमन्नपामायतनम् आयतनवान् भवति यो मुष्यतपदायतनं वेद आयतनवान् भवति आपो वा अमुष्यतपदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति चतुर्भावायतनम् आयतनवान् भवति यश्चन्द्रमदायतनं वेद आयतनवान् भवति आपो वै चन्द्रमदायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति नक्षत्राणि वापामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रसीय साहिने नमो वयं वै श्रवणाय कुर्महे तमे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः यदक्षरपदपृष्ठं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवनारायणि नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्वता ईश्वरः अपराधसहस्राणि क्रियन्ते हर्निशं मया
दासोऽयमिति मत्वा क्षमस्व ईश्वरः अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष ईश्वरः हरि ओं तत्सत् ईश्वरार्पणमस्तु श्रीगुरुभ्यो नमः हरि गजानना गजानना
शंकर जय शिव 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 राधे श्याम पांडुरंग विठ्ठल रखमाई
मारुति शांति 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 समस्त लोक सुखिनो भवन्तु समस्त लोक सुखिनो भवन्तु समस्त लोक सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की जय।